अथ श्री महामृत्युञ्जय स्तोत्रम्। ॐ नमः शिवाय। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तार आदिकर्तारमेश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुगरोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिव सन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं। जन्म मृत्यु जरा रोगैः पीडितं कर्म बन्धने। तावकस्सद्गतः प्राण स्वचित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यामनं जपे। नमः शिवाय सांबाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्री गणेशाय नमः। अथ श्री कुलदेवी स्तोत्रम्। नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिक ज्ञान प्रकाशिनी। वन्दे श्रीकुलपूज्या त्वं कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्या महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेव प्रियं करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां कुलगौरवां। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना कुलेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अथ श्री कुलदेवी रक्षास्तोत्रम्। ॐ नमः कुलदेव्यै नमः शक्तिरूपिण्यै सर्वसिद्धिप्रदायिन्यै रक्ष मां सङ्कटात् सदा। कुलाचलनिवासिनी त्वं सर्वमङ्गलकारिणी दुष्टभूतविनाशिनी पालय मां दयानिधे। अग्निजलवारुणानि च मारुतादिकसङ्कटानि त्वं भक्तं नाशयाम्यासु इत्युक्तां मां रक्षस्वदा। शत्रुरोगभयादुःखात् कुलनाशविनाशनात् त्वम् एके हि देवी शक्तिः पालय मां निरन्तरम्। चिन्मात्रे परमा शक्तिः कुलदीप्तिः कुलप्रभा नमामि त्वां नमो नमः भवसागरतारिणीं मा। रक्ताम्बरा महारौद्री महाकाली महेश्वरी कुलदेवी नमस्तुभ्यम् अमेध्यात्मां विमोचय। सर्वदेवमयी देवी सर्वपीडाविनाशिनी प्रसन्ना भव मे नित्यं सौभाग्यं देहि मे शुभे। राज्यं यशः सुतं लक्ष्मीं विद्यां बलं च देहि मे। भक्तानां त्वं जननी देवी कुलपूज्या नमोऽस्तु ते। रात्रौ च दिवसा यावत् सङ्कटं यन्निपत्यये। त्वन्दामस्मरणात् सर्वं नश्यते क्षणमात्रतः। मया दुष्टं व्याधिपीडां चोरभीतिं भयादपि निवारयस्व मे देवी शरणागतवत्सले। इदं स्तोत्रं पठे नित्यं श्रद्धया यः समाहितः सर्वकष्टविनिर्मुक्तः स्यात्कुलं च विमलयेत्। ॐ पितृभ्यो नमः। श्री पितृक्षमा प्रार्थना स्तोत्रम्। नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः। श्राद्धव्रततपो होम दानभोगविवर्जितः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे। पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्याह्यापराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। बोलिए ॐ पितृभ्यो नमः। पितृकुल रक्षा स्तोत्र। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितं। येषां कृपा बलाद्धर्मः सत्यं श्रद्धा च वर्धते ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकार प्रियां नित्यं स्वधा भोजी महायस ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थितः कुलस्य मङ्गलं कुर्युः संकटं नाशयन्तु ते। ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः। आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे तेषां प्रसादमात्रेण सर्वसम्पद्भवेत्कुले। अथ श्री महामृत्युञ्जय स्तोत्रम्। ॐ नमः शिवाय। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं। किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तारौ आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुगरोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगैः पीडितं कर्मबन्धने। तावकसद्गतः प्राण स्वचित्तोऽहं सदा मृड। इति विज्ञाप्य देवेशं त्र्यम्बकाख्यामनं जपे। नमः शिवाय सांबाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्री गणेशाय नमः। अथ श्री कुलदेवी स्तोत्रम्। नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिक ज्ञान प्रकाशिनी। वन्दे श्रीकुलपूज्या त्वं कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्या महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेव प्रियं करे बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां कुलगौरवां। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना कुलेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अथ श्री कुलदेवी रक्षास्तोत्रम्। ॐ नमः कुलदेव्यै नमः शक्तिरूपिण्यै सर्वसिद्धिप्रदायिन्यै रक्ष मां सङ्कटात् सदा। कुलाचलनिवासिनी त्वं सर्वमङ्गलकारिणी दुष्टभूतविनाशिनी पालय मां दयानिधे। अग्निजलवारुणानि च मारुतादिकसङ्कटानि त्वं भक्तं नाशयाम्यासु इत्युक्तां मां रक्षस्वदा। शत्रुरोगभयादुःखात् कुलनाशविनाशनात् त्वम् एके हि देवी शक्तिः पालय मां निरन्तरम्। चिन्मात्रे परमा शक्तिः कुलदीप्तिः कुलप्रभा नमामि त्वां नमो नमः भवसागरतारिणीं मा। रक्ताम्बरा महारौद्री महाकाली महेश्वरी कुलदेवी नमस्तुभ्यम् अमेध्यात्मां विमोचय। सर्वदेवमयी देवी सर्वपीडा विनाशिनी प्रसन्ना भव मे नित्यं सौभाग्यं देहि मे शुभे। राज्यं यशः सुतं लक्ष्मीं विद्यां बलं च देहि मे। भक्तानां त्वं जननी देवी कुलपूज्या नमोऽस्तु ते। रात्रौ च दिवसा यावत् सङ्कटं यन्निपत्यये त्वन्दामस्मरणात् सर्वं नश्यते क्षणमात्रतः। मया दुष्टं व्याधिपीडां चोरभीतिं भयादपि निवारयस्व मे देवी शरणागतवत्सले। इदं स्तोत्रं पठे नित्यं। श्रद्धया यः समाहितः। सर्वकष्टविनिर्मुक्तः स्यात्कुलं च विमलयेत्। ॐ पितृभ्यो नमः। श्री पितृक्षमा प्रार्थना स्तोत्रम्। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः। श्राद्धव्रततपो होम दानभोगविवर्जितः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे। पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्याह्यापराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। बोलिए ॐ पितृभ्यो नमः। पितृकुल रक्षा स्तोत्र। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितं। येषां कृपा बलाद्धर्मः सत्यं श्रद्धा च वर्धते ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकार प्रियां नित्यं स्वधा भोजी महायस ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थितः कुलस्य मङ्गलं कुर्युः संकटं नाशयन्तु ते। ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः। आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे तेषां प्रसादमात्रेण सर्वसम्पद्भवेत्कुले। अथ श्री महामृत्युञ्जय स्तोत्रम्। ॐ नमः शिवाय। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तारौ आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुगरोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगैः पीडितं कर्मबन्धने। तावकस्सद्गतः प्राण स्वचित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यामनं जपे। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीगणेशाय नमः। अथ श्री कुलदेवी स्तोत्रम्। नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिक ज्ञान प्रकाशिनी। वन्दे श्रीकुलपूज्या त्वं कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्या महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेव प्रियं करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां कुलगौरवां। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनम्। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अथ श्री कुलदेवी रक्षास्तोत्रम्। ॐ नमः कुलदेव्यै नमः शक्तिरूपिण्यै सर्वसिद्धिप्रदायिन्यै रक्ष मां सङ्कटात् सदा। कुलाचलनिवासिनी त्वं सर्वमङ्गलकारिणी दुष्टभूतविनाशिनी पालय मां दयानिधे। अग्निजलवारुणानि च मारुतादिकसङ्कटानि त्वं भक्तं नाशयाम्यासु इत्युक्तां मां रक्षस्वदा। शत्रुरोगभयादुःखात् कुलनाशविनाशनात् त्वम् एके हि देवी शक्तिः पालय मां निरन्तरम्। चिन्मात्रे परमा शक्तिः कुलदीप्तिः कुलप्रभा नमामि त्वां नमो नमः भवसागरतारिणीं मा। रक्ताम्बरा महारौद्री महाकाली महेश्वरी कुलदेवी नमस्तुभ्यम् अमेध्यात्मां विमोचय। सर्वदेवमयी देवी सर्वपीडा विनाशिनी प्रसन्ना भव मे नित्यं सौभाग्यं देहि मे शुभे। राज्यं यशः सुतं लक्ष्मीं विद्यां बलं च देहि मे। भक्तानां त्वं जननी देवी कुलपूज्या नमोऽस्तु ते। रात्रौ च दिवसा यावत् सङ्कटं यन्निपत्यये त्वन्दामस्मरणात् सर्वं नश्यते क्षणमात्रतः। मया दुष्टं व्याधिपीडां चोरभीतिं भयादपि निवारयस्व मे देवी शरणागतवत्सले। इदं स्तोत्रं पठे नित्यं श्रद्धया यः समाहितः सर्वकष्टविनिर्मुक्तः स्यात्कुलं च विमलयेत्। ॐ पितृभ्यो नमः। श्री पितृक्षमा प्रार्थना स्तोत्रम्। नमः पितृगणेशाय। सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः। श्राद्धव्रततपो होम दानभोगविवर्जितः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे। पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्याह्यापराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। बोलिए ॐ पितृभ्यो नमः। पितृकुल रक्षा स्तोत्र। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितं। येषां कृपा बलाद्धर्मः सत्यं श्रद्धा च वर्धते ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकार प्रियां नित्यं स्वधा भोजी महायस ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थितः कुलस्य मङ्गलं कुर्युः संकटं नाशयन्तु ते। ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः। आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे तेषां प्रसादमात्रेण सर्वसम्पद्भवेत् कुले। अथ श्री महामृत्युञ्जय स्तोत्रम्। ॐ नमः शिवाय। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं। किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्रक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तारौ आदिकर्तारमेश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुगरोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिव सन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगैः पीडितं कर्मबन्धने। तावकसद्गतः प्राण स्वचित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यामनं जपे। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्री गणेशाय नमः। अथ श्री कुलदेवी स्तोत्रम्। नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता। कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या त्वं कुलाम्बा कुलरक्षिणी। वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी। विश्ववन्द्या महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेव प्रियं करे बालानां हितकारिणी। कुलवृद्धिकरी माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी। प्रकटितां सुरेशानि वन्दे त्वां कुलगौरवां। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत्। तस्य वृद्धिकुले जातः प्रसन्ना कुलेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अथ श्री कुलदेवी रक्षास्तोत्रम्। ॐ नमः कुलदेव्यै नमः शक्तिरूपिण्यै सर्वसिद्धिप्रदायिन्यै रक्ष मां सङ्कटात् सदा। कुलाचलनिवासिनी त्वं सर्वमङ्गलकारिणी। दुष्टभूतविनाशिनी पालय मां दयानिधे। अग्निजलवारुणानि च मारुतादिकसङ्कटानि त्वं भक्तं नाशयाम्यासु इत्युक्तां मां रक्षस्वदा। शत्रुरोगभयादुःखात् कुलनाशविनाशनात् त्वम् एके हि देवी शक्तिः पालय मां निरन्तरम्। चिन्मात्रे परमा शक्तिः कुलदीप्तिः कुलप्रभा। नमामि त्वां नमो नमः भवसागरतारिणीं मा। रक्ताम्बरा महारौद्री महाकाली महेश्वरी। कुलदेवी नमस्तुभ्यम् अमेध्यात्मां विमोचय। सर्वदेवमयी देवी सर्वपीडा विनाशिनी। प्रसन्ना भव मे नित्यं सौभाग्यं देहि मे शुभे। राज्यं यशः सुतं लक्ष्मीं विद्यां बलं च देहि मे। भक्तानां त्वं जननी देवी कुलपूज्या नमोऽस्तु ते। रात्रौ च दिवसा यावत् सङ्कटं यन्निपत्यये। त्वन्दामस्मरणात् सर्वं नश्यते क्षणमात्रतः। मया दुष्टं व्याधिपीडां चोरभीतिं भयादपि निवारयस्व मे देवी शरणागतवत्सले। इदं स्तोत्रं पठे नित्यं श्रद्धया यः समाहितः। सर्वकष्टविनिर्मुक्तः स्यात्कुलं च विमलयेत्। ॐ पितृभ्यो नमः। श्री पितृक्षमा प्रार्थना स्तोत्रम्। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा। मातृपितृपुरोगमाः। श्राद्धव्रततपो होम दानभोगविवर्जितः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे। पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्याह्यापराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। बोलिए ॐ पितृभ्यो नमः। पितृकुल रक्षा स्तोत्र। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितं। येषां कृपा बलाद्धर्मः सत्यं श्रद्धा च वर्धते ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकार प्रियां नित्यं स्वधा भोजी महायस ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थितः कुलस्य मङ्गलं कुर्युः संकटं नाशयन्तु ते। ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे तेषां प्रसादमात्रेण सर्वसम्पद्भवेत्कुले। अथ श्री महामृत्युञ्जय स्तोत्रम्। ॐ नमः शिवाय। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तार आदिकर्तारमेश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुगरोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगैः पीडितं कर्मबन्धने। तावकस्सद्गतः प्राण स्वचित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यामनं जपे। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्री गणेशाय नमः। अथ श्री कुलदेवी स्तोत्रम्। नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिक ज्ञान प्रकाशिनी। वन्दे श्रीकुलपूज्या त्वं कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी। विश्ववन्द्या महाघोरां त्राहि मां शरणागतः। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेव प्रियं करे बालानां हितकारिणी। कुलवृद्धिकरी माता त्राहि मां शरणागतम्। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी। प्रकटितां सुरेशानि वन्दे त्वां कुलगौरवां। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत्। तस्य वृद्धिकुले जातः प्रसन्ना कुलेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अथ श्री कुलदेवी रक्षास्तोत्रम्। ॐ नमः कुलदेव्यै नमः शक्तिरूपिण्यै सर्वसिद्धिप्रदायिन्यै रक्ष मां सङ्कटात् सदा। कुलाचलनिवासिनी त्वं सर्वमङ्गलकारिणी। दुष्टभूतविनाशिनी पालय मां दयानिधे। अग्निजलवारुणानि च मारुतादिकसङ्कटानि त्वं भक्तं नाशयाम्यासु इत्युक्तां मां रक्षस्वदा। शत्रुरोगभयादुःखात् कुलनाशविनाशनात् त्वम् एके हि देवी शक्तिः पालय मां निरन्तरम्। चिन्मात्रे परमा शक्तिः कुलदीप्तिः कुलप्रभा। नमामि त्वां नमो नमः भवसागरतारिणीं मा। रक्ताम्बरा महारौद्री महाकाली महेश्वरी। कुलदेवी नमस्तुभ्यम् अमेध्यात्मां विमोचय। सर्वदेवमयी देवी सर्वपीडाविनाशिनी। प्रसन्ना भव मे नित्यं सौभाग्यं देहि मे शुभे। राज्यं यशः सुतं लक्ष्मीं विद्यां बलं च देहि मे। भक्तानां त्वं जननी देवी कुलपूज्या नमोऽस्तु ते। रात्रौ च दिवसा यावत् सङ्कटं यन्निपत्यये। त्वन्दामस्मरणात् सर्वं नश्यते क्षणमात्रतः। मया दुष्टं व्याधिपीडां चोरभीतिं भयादपि निवारयस्व मे देवी शरणागतवत्सले। इदं स्तोत्रं पठे नित्यं श्रद्धया यः समाहितः। सर्वकष्टविनिर्मुक्तः स्यात्कुलं च विमलयेत्। ॐ पितृभ्यो नमः। श्री पितृक्षमा प्रार्थना स्तोत्रम्। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः। श्राद्धव्रततपो होम दानभोगविवर्जितः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे। पितृलोकगतः सर्वे। मातामह पुरोगमः। आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्याह्यापराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। बोलिए ओम पितृभ्यो नमः। पितृकुल रक्षा स्तोत्र। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितं। येषां कृपा बलाद्धर्मः सत्यं श्रद्धा च वर्धते ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा। स्वधाकार प्रियां नित्यं स्वधा भोजी महायस ते पितरः कृपालुश्च गृहं मे सुखमावहत्। कुलदेवतया सार्घं पितरः सर्वदा स्थितः कुलस्य मङ्गलं कुर्युः संकटं नाशयन्तु ते। ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं। सदा कुलहितार्थाय पितरः पार्श्वमेव नः। आयुः श्रीं च धनं धान्यं प्रजां च ददतां सुखं। यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा। तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा। सर्वपितृनमस्कृत्य नमोऽस्तु कुलरक्षिणे तेषां प्रसादमात्रेण सर्वसम्पद्भवेत् कुले।